ॐ श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। एकदन्तस्तुतिः। नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनम् वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितम् मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं पुनस्तुष्टावनारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शनसुधापानात् धतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्ऋते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपोऽवदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः एकदन्त उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात् नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितम् मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा
इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमाय ते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शनसुधापानात् व्रतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्ऋते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपोऽवदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः एकदन्त उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात् नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश
नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शनसुधापानात् धृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्ऋते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपोऽवदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः एकदन्तौ उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात् नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं पुनस्तुष्टावनारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शनसुधापानात्
धृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्ऋते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपोऽवदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः एकदन्त उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात् नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं पुनस्तुष्टावनारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शनसुधापानात् धृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्ऋते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपोऽवदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः
एकदन्त उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात् नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितम् मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं पुनस्तुष्टावनारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च तद्दर्शनसुधापानात् गतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्ऋते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपोऽवदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः एकदन्त उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः
सोऽपि सद्गतिमाप्नुयात्। नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च तद्दर्शनसुधापानात् गतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्ऋते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपोऽवदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः एकदन्त उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात् नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं
पुनस्तुष्टावनारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च तद्दर्शनसुधापानात् धतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्ऋते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः एकदन्त उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात् नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणीविहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् तद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्ता पूजयामास भक्तिभावसमन्वितः पूजयित्वा गणेशानं पुनस्तुष्टावनारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च अभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वैतुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये
एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्ढये हर्त्रे कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शनसुधापानात् धृतं मे भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्धृते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदी इत्युक्त्वा विररामाथ तं पुनर्गणपोऽवदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला फलश्रुतिः एकदन्त उवाच न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यति त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात्